श्री गणेशाय नमः। अथ श्री स्वधा स्तोत्र। ब्रह्मोवाच। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्यात्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणा। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनिकामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्म पूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। स स्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां स लभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनिकामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका शापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन। चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनिकामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठातृदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां। तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः। सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः। मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत्। श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः। लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः। प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी। श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे। सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा। निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि। तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु। स्वधोच्चारणमात्रेण तीर्थस्नायी भवेन्नरः मुच्यते सर्वपापेभ्यो वाजपेयफलं लभेत्। स्वधा स्वधा स्वधेत्येवं यदि वारत्रयं स्मरेत् श्राद्धस्य फलमाप्नोति कालतर्पणयोस्तथा। श्राद्धकाले स्वधास्तोत्रं यः शृणोति समाहितः लभेच्छ्राद्धशतानां च पुण्यमेव न संशयः। स्वधा स्वधा स्वधेत्येवं त्रिसन्ध्यं यः पठेन्नरः प्रियां विनीतां सलभेत् साध्वीं पुत्रं गुणान्वितां। पितॄणां प्राणतुल्या त्वं द्विजजीवनरूपिणी श्राद्धाधिष्ठात्रिदेवी च श्राद्धादीनां फलप्रदा। बहिर्मन्मनसो गच्छ पितॄणां तुष्टिहेतवे सम्प्रीतये द्विजातीनां गृहिणां वृद्धिहेतवे। नित्यानित्यस्वरूपासि गुणरूपासि सूरते। आविर्भावस्तिरोभावः सृष्टौ च प्रलये तव। ॐ स्वस्ति च नमः स्वाहा। स्वधा त्वं दक्षिणा तथा निरूपिताश्चतुर्वेदे षट्प्रशस्ताश्च कर्मिणां। पुरासि त्वं स्वधा गोपी गोलोके राधिका सखी। धृतोरसि स्वधात्मानं कृतं तेन स्वधा स्मृता। धृताशोरसि कृष्णेन यतस्तेन स्वधा स्मृता। ध्वस्ता त्वं राधिका सापात् गोलोकविश्वमागता। कृष्णाश्लिष्टा तया दृष्टा पुरा वृन्दावने वने। कृष्णालिङ्गनपुण्येन भूता मे मानसी सुता। अतृप्तसुरते तेन चतुर्णां स्वामिनां प्रिया। स्वाहा सा सुन्दरी गोपी पुरासीत् राधिका सखी। रतौ स्वयं कृष्णमाह तेन स्वाहा प्रकीर्तिता। कृष्णेन सार्धं सुचिरं वसन्ते रासमण्डले। प्रमत्ता सुरते श्लिष्टा दृष्टा सा राधया पुरा। तस्याः शापेन सा ध्वस्ता गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सम्भूद्वहनि कामिनी। पवित्ररूपा परमादेव अद्यैर्वन्दिता नृभिः। यन्नामोच्चारणेनैव नरो मुच्येत पातकात्। या सुशीलाभिधा गोपी पुरासीत् राधिका सखी। उवास दक्षिणे क्रोडे कृष्णस्य च महात्मनः। प्रध्वस्ता सा च तच्छापात् गोलोकाद्विश्वमागता। कृष्णालिङ्गनपुण्येन सा बभूव च दक्षिणा। सा प्रेयसी रतो दक्षा प्रशस्ता सर्वकर्मसु। उवास दक्षिणे भर्तुर्दक्षिणा तेन कीर्तिता। गोप्यो बभूवुस्तिस्रो वै स्वधा स्वाहा च दक्षिणा। कर्मिणां कर्मपूर्णार्थं पुरा चैवेश्वरेच्छया। इत्येवमुक्त्वा स ब्रह्मा ब्रह्मलोके च संसदि तस्थौ च सहसा सद्यः स्वधा साविर्बभूवः। तदा पितृभ्यः प्रददौ तामेव कमलाननां तां सम्प्राप्य ययुस्ते च पितरश्च प्रहर्षिताः। स्वधास्तोत्रमिदं पुण्यं यः शृणोति समाहितः सस्नातः सर्वतीर्थेषु वेदपाठफलं लभेत्। श्रीपितृदेवार्पणमस्तु।